Namaste devotees. Today it is a very special Mangalvar because today a very auspicious yoga named Vajra Yoga has come. So I have chanted a very powerful Mother Goddess Durga mantra today. This mantra removes fear, stress and anxiety, gives protection from unfavorable events and gives leadership quality. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Jai Ma Durga. दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये
शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये
शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये
शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये
शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम्
आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय।
दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय। दृष्ट्वा भीतस्य धातुः स्तुतिभिरभिनुताम् आशुतौ नाशयन्तीं दुर्गां देवीं प्रपद्ये शरणमहमशेषापदुन्मूलनाय।